ಶ್ರೀ ಮಹಾಗಣಾಧಿಪತಯೇ ನಮಃ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಶ್ರೀ ಮಹಾಸರಸ್ವತ್ಯೈ నమః. మహాగణపతి సహస్రనామ స్తోత్రం 151వ శ్లోకం నుంచి. చతుర్దశేంద్ర వరద చతుర్దశమను ప్రభు చతుర్దశాద్య విద్యాఢ్య చతుర్దశ జగత్పతి సామ పంచదశ పంచదశీ సీతాంసు నిర్మలః తిథి పంచదశాకారస్థిత్యా పంచదశార్చితః షోడశాధార నిలయ షోడశస్వరమాతృకః షోడశాంతపదావాస షోడశేందుకలాత్మకః కళా సప్తదశీ సప్తదశ సప్తదశాక్షరః అష్టాదశద్వీపపతిః అష్టాదశ పురాణకృత్ అష్టాదశౌషధీ సృష్టిః అష్టాదశ విధిః స్మృతః అష్టాదశ లిపి వ్యష్టి సమిష్టి జ్ఞానకోవిదః అష్టాదశాన్న సంపత్తిః అష్టాదశ విజాక్తికృత్ ఏకవింశ పుమానేక వింశత్యంగుళిపల్లవః చతుర్వింశతి తత్వాత్మా పంచవింశాఖ్య పూరుషః సప్తవింశతి తారేషః సప్తవింశతి యోగకృత్ ద్వాత్రింశద్భైరవాధీశః చతుస్త్రింశన్మహాహ్రదః షట్త్రింశత్తత్వసంభూతిః అష్టత్రింశత్కళాత్మకః పంచాశద్విష్ణుశక్తిశ పంచాశన్మాతృకాలయః ద్విపంచాశద్వపుః శ్రేణీ త్రిషష్ట్యక్షర సంశ్రయః పంచాశదక్షర శ్రేణీ పంచాశద్రుద్ర విగ్రహః చతుషష్టి మహాసిద్ధి యోగినీ వృందవందితః నమదేకోన పంచాశన్ మరుద్వర్గ నిరర్గలః చతుషష్ట్యర్థ నిర్ణేత చతుషష్టి కళానిధిః అష్టషష్టి మహాతీర్థ క్షేత్ర భైరవ వందితః చతుర్నవతి మంత్రాత్మా షణ్ణవత్యధిక ప్రభుః శతానంద శతధృతి శతపత్రాయతే క్షణః శతానీక శతమఖ శతధారావరాయుధః సహస్రపత్ర నిలయ సహస్రఫణిభూషణః సహస్రశీర్షా పురుష సహస్రాక్ష సహస్రపాత్ సహస్రనామ సంస్తుత్య సహస్రాక్ష బలాపహః దశసాహస్ర ఫణిభృత్ ఫణిరాజకృతాసనః అష్టాశీతి సహస్రాద్య మహర్షి స్తోత్ర పాఠితః లక్షాధార ప్రియాధారో లక్షాధార మనోమయః చతుర్లక్ష జప ప్రీతః చతుర్లక్ష ప్రకాశకః చతురశీతి లక్షాణాం జీవానాం దేహ సంస్థితః కోటి సూర్య ప్రతీకాశ కోటి చంద్రాంశు నిర్మలః
शिवोद्भवाद्यष्टकोटिवैनायकदुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयत्वद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसाख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः। फलश्रुति इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहं नरः करस्थं तस्य सकलम् ऐहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमभिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संवननं विश्वसंवादो वेदपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा धनधान्यादिवृद्धिश्च सकृदस्य जपाद्भवेत् वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्धे सदा सस्तस्य जायते धर्मार्थकाममोक्षाणाम् अनायासेन साधनम् शाकिनी डाकिनी रक्षो यक्षग्रहभयापहम् साम्राज्यसुखदम् सर्वसपत्नमदमर्दनम् समस्तकलहध्वंसि दग्धबीजप्ररोहणम् दुःस्वप्नशमनम् क्रुद्धस्वामिचित्तप्रसादनम् षड्वर्गाष्टमहासिद्धित्रिकालज्ञानकारणम् परकृत्यप्रशमनम् परचक्रप्रमर्दनम् सङ्ग्राममार्गे सवेषामिदमेकम् जयावहम् सर्ववन्ध्यत्वदोषघ्नम् गर्भरक्षैककारणम् पठ्यते पत्यहं यत्र स्तोत्रम् गणपतेरिदम् देशे तत्र न दुर्भिक्षमीतयो दुरितानि च न तद्गेहं जहाति श्रीर्यत्रायं जप्यते स्तवः क्षयकुष्ठप्रमेहास्य भगन्धरविसूचिकाः गुल्मं प्लीहानमशमानमतिसारं महोदरम् कासं श्वासमुदावर्तं शूलं शोभामयोदरम् शिरोरोगं वमिं हिक्कां गण्डमालामरोचकम् वातापित्तकफद्वन्द्व त्रिदोषजनितज्वरम् आगन्तु विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगदोषादिसम्भवम् सर्वं प्रशमयत्याशु स्तोत्रस्यास्य सकृज्जपः प्राप्यतेऽस्य जपात् सिद्धिस्त्रीशूद्रैः पतितैरपि सहस्रनाममन्त्रोऽयं जपितव्यः सुभाप्तये
महागणपतेः स्तोत्रं सकामः प्रजपन्निदम् इच्छया सकलान् भोगानुपभुज्येह पार्थिवान् मनोरथफलैः दिव्यैः व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्रब्रह्म सर्वादिसद्मसु कामरूपः कामगतिः कामदः कामदेश्वरः भुक्त्वा यथेप्सितान् भोगानभीष्टैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दी नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्रनिर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुतः निरन्तरे निराबाधे परमानन्दसंहिते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृते यो नामभिर्हुतैर्दत्तैः पूजयेदर्चयेन्नरः राजानो वश्यतां यान्ति रिपवो यान्ति दासताम् तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभाश्चेष्टसिद्धयः मूलमन्त्रादपि स्तोत्रमिदं प्रियतमं मम नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि दुर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैः विशेषेण कुर्याद् भक्तिसु संयुतः तस्येप्सितं धनं धान्यम् ऐश्वर्यं विजयो यशः भविष्यति न सन्देहः पुत्रपौत्रादिकं सुखम् इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतः व्याकृतं चर्चितं ध्यातं विमृष्टमभिवन्दितम् इहामुत्र च विश्वेषां विश्वैश्वर्यप्रदायकम् स्वच्छन्दचारिणाप्येष येन सन्धार्यते स्तवः स रक्ष्यते शिवोद्भूतैः गणैरध्यक्षकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम् दानैरशेषैः अखिलैर्वृत्तैश्च तीर्थैरशेषैः अखिलैर्मखैश्च न तत्फलं विन्दति यद्गणेशसहस्रनामस्मरणेन सद्यः एतन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोज्जिहाने सायं मध्यं दिने वा त्रिश्रवणमथवा सततं वाजनो यः स स्यादैश्वर्यधुर्यः प्रभवति वचसां कीर्तिमुच्चैस्तनोति दारिद्र्यं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः अकिञ्चनोऽप्येकचित्तो नियतो नियतासनः प्रजपंश्चतुरो मासान् गणेशार्चन तत्परः
दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीं इत्याज्ञा पारमेश्वरी। आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चार्तिनाशः कीर्तिर्नित्यावदाता भवति खलु न वा कान्तिरव्याजभव्या। पुत्राः सन्तः कळत्रं गुणवदभिमतं यद्यदन्यच्च तत्तन्नित्यम्। यस्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम्। गणञ्जयो गणपतिर्हेरम्बो धरणीधरः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः। अमोघसिद्धिः अमृतमन्त्रः चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः कलः। काश्यपो नन्दनो वाचा सिद्धो डुण्ढिर्विनायकः मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान्। उपायनं ददेद्भक्त्या मत्प्रसादं चिकीर्षति वत्सरं विघ्नराजोऽस्य तथ्यमिष्टार्थसिद्धये। यस्तौति मद्गतमना ममाराधनतत्परः स्तुतो नाम्ना सहस्रेण तेनाहं नात्र संशयः। नमो नमः सुरवरपूजिताङ्घ्रये नमो नमः निरुपममङ्गलात्मने नमो नमो विपुलदयैकसिद्धये नमो नमः करिकलभाननायते। किङ्किणी गणरचितचरणः प्रकटितगुरुमितचारुकर्णः मदजललहरी कलितकपोलः शमयतु दुरितं गणपतिनाम्ना। इति श्रीगणेशपुराणे उपासनाखण्डे ईश्वरगणेशसंवादे गणेशसहस्रनामस्तोत्रं नाम षट्चत्वारिंशोऽध्यायः। ॐ श्रीमहागणपतिसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीमहागणपतये नमः। हरिः ओम्।